ब्रह्माण्डादर्बहिर्व्याप्तो वेङ्कटात्रिगदाधरः वेङ्कटात्रिगदाधर ॐ नमगिति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतम् नाम्नां सहस्रं सम्प्राव्यं पवित्रं पुण्यवर्धनम् श्रवणात् सर्वदोषघ्नं रोगघ्नं मृत्युनाशनं दारिद्र्यवेतनं धर्म्यं सर्वैश्वर्यफलप्रदं कालाहिविषवेच्छेदे ज्वरभस्मारपञ्जनम् त्रक्षुक्षयकरं राजरगपीडा निवारणम् ब्रह्मराक्षस कोस्माण्डवे दालभयभञ्जनम् विद्याभिलाक्षि विद्यावान् धनार्ति धनवान् भवेत् अनन्तकल्पजीवे स्यातायुष्कामो महायशः पुत्रार्थे सुगुणान् पुत्रान् लभेत् दायुष्मदस्ततः सङ्ग्रामे शत्रुविजये सभायां प्रतिभाति चेत् दिव्यैर्नाभिरेभिस्तो तुलसी भोजनात्सकृत् वैकुण्ठवासी भगवच्चतुर्सो विष्णुसन्निधौ कल्कारभोजनान् मासाद्वितीय इव यक्षरट् नीलोद्बलार्चनात् सर्वराजपूज्य सदा भवेत् कृत्संस्थितैर्नामभेस्तो भूयादृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं स प्रयच्छति त्रिसन्तं यो जपिन्नित्यं सम्भोज्य विधिना विभुं त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशो यमे मासादलक्ष्मीनाश स्याद्विमासात् स्यान्नरेन्द्ररथ त्रिमासान् महतैश्वर्यं तद सम्भाषणं भवेत् मासं पठन्यो कर्मपूर्तिं स समवाप्नुयात् मार्गभ्रष्टस्य सन्मार्गं कदस्व स्वं स्वकीयगम् साञ्चल्य चिन्तो साञ्चल्यं मनस्वास्थ्यं सकच्छति आयुरारोग्यमैश्वर्यं ज्ञानं मोक्षं स विन्दते सर्वान् कामान् वाप्नोति शाश्वतं सपदं तदा सत्यं सत्यं पुनः सत्यं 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 न संशयः इति श्री वेङ्कटेश सहस्रनामस्तोत्रम् समाप्तम्। ॐ नमो नारायणाय।